योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयति अखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम् या सत्संस्कृति संप्रदाय जननी या सर्वविद्या प्रसूः या देशस्य जनस्य सर्ववचसाञ्च ऐक्यप्रदानोद्यता या वेदोपनिषत्पुराणचय सत्काव्यश्रिया राजते सा भाषाद्युसदां सदा विजयताम् आचन्द्रतारारुणं रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरं वन्दे भारतमातरं सभाय नमः प्रधान उपन्यासः अभवदिति चिन्तयामि अल्लु भास्कर रेड्डी महोदयः सर्वतोमुखं संस्कृतस्य वैभवं प्राशंसन् ते पूर्वमेव सम्यक् विवृतवन्तः इतः परं मया न वक्तव्यं किमपि अस्ति तथापि मुख्यवक्तृत्वेन न वदामि केवलं संस्कृतशिक्षकप्रशिक्षणशिबिरं संस्कृतेन आरब्धव्यमिति कृत्वा किञ्चित् भाषणं कर्तुं प्रयत्नं करोमि मुख्यविषयः सर्वोपि सुपरिचितया आन्ध्रभाषया महोदयः सुसंस्कृतं विषयविमर्शनं कृतवान् आदित्यमहोदयः अपि तस्य प्रारम्भं कृतवानेव एतत् कलाशाला आदित्यकलाशाला एतत् स्थानमपि आदित्यस्यैव स्थानम् एतत् पीठं भास्करपीठम् एष प्रसङ्गः प्रभाकरस्य प्रसङ्गः सर्वं सूर्यमयं जगत् अत्र एकैकः छात्रः अपि सूर्यः भवेत् एकैका छात्रा अपि सवितृशक्तिः भवेत् अतः यदा एषा सर्वा परिषत् संस्कृत भास्कर अरुण उदय परिषद् यदा भवति तदा अस्माकं जगत् एतस्य नेल्लूरुग्रामस्य नेल्लूरुनगरस्य कृते जगत् सर्वं सेवकं भविष्यति अतः तादृशं बलम् इदानीं वयम् अत्र प्राप्तवन्तः महोदयः पूर्वमेव सूचितवान् अत्र कार्यकर्तारः मुखेन वक्तुमपि संकोचं कुर्वन्ति एवम् आवश्यकं स्वीकर्तुमपि संकोचं कुर्वन्ति किन्तु इतः परम् अहं कार्यभारं वक्ष्यामि प्रतिवर्षमपि एतादृशं कार्यं भवतु इति भास्करमहोदयः आश्वासनं दत्तवान् एतत् नेल्लूरु कार्यक्रमस्य एषः विशेषः अतः प्रतिवर्षम् अवश्यमेव यथा विजयवाटिकायां प्रतिवर्षम् एकः महान् उत्सवः भवति संस्कृतसप्ताहमहोत्सवः इति गर्तपुर्यां यथा भवति संस्कृतसप्ताहमहोत्सवः एवम् आगामिकाले नेल्लूरु जनपदकेन्द्रे नेल्लूरुग्रामे विशिष्टसंस्कृतसप्ताहः प्रतिवर्षं भविष्यति
अतः तदर्थं प्रथमं बलं स्वीकुर्वन्तु इति अहं विज्ञापयामि. कार्यकर्तारः यदा बलवन्तः भवन्ति तदा कार्यं सम्यक् भवति. वस्तुतः बलं बाह्यं बलं नावश्यकं, बलं आत्मबलम् आवश्यकम्. अतः अत्र अहमिदानीं चिन्तितवान् आदित्यमहोदयः एवं भास्करमहोदयः अपि अस्माकं बलं वर्तते. पूर्वं द्विवारं त्रिवारं अत्र शिबिराणि अभवन् किन्तु बलं न प्राप्तम्. इदानीम् एतस्मिन् शिबिरे मूलबलं प्राप्तम्. अतः इतः परं संस्कृतस्य उज्ज्वलं कार्यं वयमत्र नेल्लूरुग्रामे द्रक्ष्यामः. तदर्थम् आरम्भे एष शिक्षकप्रशिक्षणवर्गः अस्माकं प्रेरणां ददातु इति अहं विज्ञापयामि. अत्र उपविष्टाः मातरः, नेल्लूरुग्रामबालिकाः, बालकाः एवम् आन्ध्रप्रदेशतः कोणकोणतः आगताः, तिरुपतितः एवं जिल्लडमुडितः, गोवूरुतः एवं कडपतः एवं भिन्नभिन्नप्रदेशतः ये आगताः कार्यकर्तारः ते सर्वेपि स्वस्वस्थानेषु एतादृशं बलम् अस्तीति प्रथमं धैर्यं प्राप्नुवन्तु. वयं कार्यकर्तारः यदा भवामः वयम् एकः अहं किं कर्तुं शक्नोमि इति वयं चिन्तनं कुर्मः. एकः भवान् न, भवतां पृष्ठतः ऋषयः सन्ति, भवतां पृष्ठतः वृद्धाः सन्ति, भवतां पृष्ठतः भारतीयसंस्कृतिः अस्ति. अतः संस्कृतकार्यकर्तारः कदापि भयं न प्राप्नुयुः. एकः संस्कृतकार्यकर्ता इति आत्मानं कदापि न चिन्तयेम वयम्. अस्माकं पृष्ठतः पवित्रा भारतीयसंस्कृतिः अस्ति, अस्माकं पृष्ठतः ऋषयः सन्ति, अस्माकं पृष्ठतः वृद्धाः सन्ति, ते अस्मान् चालयन्ति. अतः सर्वेष्वपि नगरेषु एतादृशं वैभवम् आनेतुं वयमत्र प्रशिक्षणं प्राप्तुम् आगताः स्मः. अतः अस्माकं प्रशिक्षणम्, अस्माकं शिक्षणं एतद्वयमपि बलवत् भवतु इति अहं केवलं वदामि. अपि च महोदयः एकम् उक्तवान् अत्र चरितविजयपथे इति गीतेन प्रभावितः सन् सः उक्तवान् तेन कार्यक्रमस्य आरम्भः भवेत् इति. सः कार्यक्रमः एतेन भवति किन्तु अहम् अत्र महोदयस्य साधनापदयात्रामि अहं दृष्टवान्. अतः साधनापदयात्रायां महोदयस्य बलं बहु अस्ति. केवलं दश, पञ्चदश, विंशतिः न, शतं, द्विशतं, त्रिशतं न, द्विसहस्रं, त्रिसहस्रं, चतुस्सहस्रं, दशसहस्रमपि जनाः महोदयस्य पृष्ठतः सन्ति जनाः. अतः वयं महोदयम् एकम् अग्रे स्थापयामः तर्हि दशसहस्रजनाः अस्माकं पृष्ठतः सन्तीत्यर्थः. अतः नेल्लूरुकार्यक्रमः सम्यक् भवतु इति कृत्वा अहम् अत्र विज्ञापयामि. महोदयस्य कृते एकम् एतद् गीतं किञ्चित् परिचायितवान् किन्तु इदानीम् अस्माकम् अत्र सर्वेषामपि संस्कृतशिक्षणं न, साधनकार्यम् इति चिन्तयामः. एष समयः साधनार्थः, सार्थकः क्रियतां, पुनरलभ्यः सदवकाशः, वृथा न क्रियताम्. अस्माकं समयः एव न लभ्यते आधुनिककाले. कार्यकर्तॄणां समयः न लभ्यते, वृद्धानां समयः न लभ्यते, बालकानां समयः न लभ्यते, बालिकानां समयः न लभ्यते, मातॄणां समयः न लभ्यते. समयलाभः प्रथमं साधनीयः. यदि समयं वयं न प्राप्नुमः कार्यमेव कर्तुं न शक्नुमः. अतः कार्यकर्तॄणां कृते मम विज्ञापनमस्ति, प्रथमं समयदानं, समयलाभं.
वयं स्वीकुर्मः वयं समयलाभं प्राप्नुमः तर्हि सर्वं भवति समय एव नास्ति आधुनिककाले विनो काव्यशास्त्र विनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा इति अस्ति एक पुरातन सूक्ति विशेषः तस्मिन् सूक्ति विशेषे यः अर्थः अस्ति तदर्थम् इदानीं वयं परिपालयामः व्यसनेषु वयं कालं गमयामः इदानीम् अद्य अल्लूरु भास्कररेड्डि महोदयस्य एतत् भाषणं वयं स्वीकृत्य यदि सर्वत्रापि प्रचारं कुर्मः तर्हि सर्वग्रामेषु सर्वदेशेषु अपि संस्कृतम् अवश्यम् अनिवार्यं पठनीयमिति चिन्तनं कुर्वन्ति जनाः भवतां मनसि अभवद्वा न वा संस्कृतमेव पठनीयं संस्कृतं विना जीवनं नास्ति इति चिन्तनम् आगतं वा नागतं वा आगतं वा नागतं चेत् नागतमिति वदन्तु धैर्येण आगतं वा नागतं तर्हि समयः स्वीकृतः वा न स्वीकृतः एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्यः सदवकाशः वृथा न क्रियतां वृथा न क्रियतां ब्रह्मसुमुहूर्तोऽयमधुना चिन्तनं कार्यं संस्कृतेरभिवर्धनार्थं समयश्रद्धेयं मित्रमणयः समुत्तिष्ठत कोऽपि न उत्तिष्ठति मित्रमणयः समुत्तिष्ठत सभा नियमार्थं नोत्तिष्ठति इति अहं जानामि अतः किन्तु तेषां मनः उत्तिष्ठति मित्रमणयः समुत्तिष्ठत मास्तु वशयनं सुप्रभातं संस्कृतारुणपूर्वसन्ध्येयं सुप्रभातं संस्कृतारुणपूर्वसन्ध्येयम् एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्यः सदवकाशो वृथा न क्रियतां वृथा न क्रियतां गता रात्रिः गताः क्लेशाः गतं सम्भ्रमणम् आत्मविस्मृतिरतिक्रान्ता स्मरत विक्रमणं युवकिशोराः स्वयं कार्यं कण्टकोद्धरणम् युवकिशोराः स्वयं कार्यं कण्टकोद्धरणं नवं संक्रमणं चिरसुषुप्तिः पुनर्माभूत् भजत जागरणम् एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्यः सदवकाशो वृथा न क्रियतां वृथा न क्रियतां वृथा न क्रियतां धर्मनिधये बुधार्काय विधेयमेवार्घ्यम् धर्मनिधये बुधार्काय विधेयमेवार्घ्यं पदं कर्तुः पामरशिशोः पदं कर्तुः पामरशिशोः प्रथमसत्करणं प्रथमसत्करणं साधनपराः साधनपराः मातृचरणे जीवनं देयम् साधनपराः मातृचरणे जीवनं देयं सङ्घटनया धैर्यधनिभिः पुरःसरणीयं सङ्घटनया धैर्यधनिभिः पुरःसरणीयं पुरःसरणीयम् एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्यः सदवकाशः वृथा न क्रियतां वृथा न क्रियतां प्रतिक्षणमपि संस्कृतार्थं किमपि सञ्चिन्त्यं प्रतिक्षणमपि संस्कृतार्थं किमपि सञ्चिन्त्यं प्रतिरसनमपि अमृतवाण्याः भवतु लघुनृत्यं प्रतिरसनमपि अमृतवाण्याः भवतु लघुनृत्यं प्रतिपदमपि
प्रियं भूयात् संगतार्थानां प्रतिपदमपि प्रियं भूयात् संगतार्थानां प्रतिसदनमपि सुवृष्टि स्यात् प्रतिसदनमपि सुवृष्टि स्यात् संस्कृतश्रीणां संस्कृतिश्रीणां एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्यः सदवकाशो वृथा न क्रियतां वृथा न क्रियतां वृथा न क्रियतां शृणुत वदत च पठत लिखत च चिन्तनं कुरुत शृणुत वदत च पठत लिखत च चिन्तनं कुरुत प्रणति सेवा प्रश्नकरणैः अर्थमनुवृणुत प्रणति सेवा प्रश्नकरणैः अर्थमनुवृणुत इह सु तपसः तमसि सूर्यात् धियः प्राप्स्यामः इह सु तपसः तमसि सूर्यात् धियः प्राप्स्यामः प्रशमहृदयाः प्रयतविषयाः साधनं कुर्मः साधनं कुर्मः साधनं कुर्मः कुर्मवानवा साधनम् एष समयः साधनार्थः सार्थकः क्रियतां पुनरलभ्यः सदवकाशो वृथा न क्रियतां वृथा न क्रियतां वृथा न क्रियतां